पराधिकार चर्चा। वाराणसी नगरे कश्चन रजकः आसीत्। तस्य नाम कर्पूरपटः। कर्पूरपटस्य गृहे एकः गर्दभः एकः शुनकः च आसीत्। एकस्मिन् दिने मध्यरात्रसमये कश्चन चोरः कर्पूरपटस्य गृहस्य प्राङ्गणं प्रविष्टवान्। तत्रैव गर्दभः शुनकः च आसीत्। चोरं दृष्ट्वा अपि शुनकः भाषणं न कृतवानेव। तदा आश्चर्येण गर्दभः वदति, मित्र, किमेतत्? चोरं दृष्ट्वा अपि किमर्थं मौनं तिष्ठति? उच्चैः भाषतु, तेन स्वामी जागरितः भवति। नो चेत् एषः चोरः चौर्यं करिष्यति इति शुनकः वदति, मम कार्यविषये भवान् किमर्थं चिन्तां करोति? स्वकीयं कार्यं करोतु भवान्। भवान् न जानाति यत् अस्मत्स्वामी कीदृशः दुष्टः। गर्दभः आश्चर्येण पृच्छति, एवं वा? तत्कथम्? शुनकः उत्तरं वदति, किमन्यत्, अहं तु अहर्निशं तस्य गृहस्य रक्षणं करोमि, तथापि सः मां प्रीत्या न पालयति एव। मम आहारदाने अपि तस्य आसक्तिः एव नास्ति। अतः अहम् अद्य तस्य गृहरक्षणकार्यं न करोमि इति गर्दभः पुनः वदति, मित्र, तथा न करणीयम्। आपत्काले स्वामिरक्षणं करणीयमेव। अतः भवान् शीघ्रम् उच्चैः भाषतु, तदा स्वामी जागरितः भवति, चोरः पलायनं करोति इति। परन्तु शुनकः गर्दभस्य वचनं न अङ्गीकरोति एव। सः वदति, यत्किमपि भवतु, अहं न भाषामि। स्वामी अपि मम उपेक्षां यत् कृतवान् तस्य फलम् अनुभवतु इति। शुनकस्य वचनं श्रुत्वा गर्दभः अतीव खिन्नः। अनन्तरं च कुपितः सः वदति, भोः दुष्ट, भवान् कृतघ्नः अस्ति। स्वामिनः कष्टकाले साहाय्यं न करोति, नरकं गच्छति भवान्। भवतु, अहमेव स्वामिनं जागरयामि इत्युक्त्वा उच्चैः इति चीत्कारशब्दं कृतवान्। तत् श्रुत्वा सुखनिद्रायां मग्नः रजकः जागरितः अभवत्। सः बहिः आगत्य, एषः दुष्टः गर्दभः मम निद्राभङ्गं कृतवान्, सम्यक् दण्डयामि एतम् इत्युक्त्वा दण्डेन गर्दभं सम्यक् ताडितवान्। गर्दभः महती वेदनाम् अनुभूतवान्। पराधिकारचर्चाम्यः कुर्यात् स्वामी तेच्छया, सविशीदति चीत्कारात् ताडितो गर्दभो यथा।